एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। इदमेकदन्ताय इदं नमः। ओम नारायणे विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। इदं विष्णुवेदं नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् स्वाहा। इदं महादेवाय इदं नमः। ओम भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्य प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। ओम कात्यायने विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा। इदं महाजगदम्बे इदं नमः। ओम ह्रीं श्रीं क्लीं आद्य कालिका परमेश्वरी स्वाहा। इदं कालिके इदं नमः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे नमः स्वाहा। इदं चामुण्डाय इदं नमः। ओम पकरपज्ञाय विद्महे महाकालाय धीमहि तन्नो श्रीराम प्रचोदयात् स्वाहा। इदं श्रीरामिदं नमः। ओम सजडसद्धाय विद्महे महाशक्तिभ्ये धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं महाशक्तिभ्ये इदं नमः। ओम सन्नो मित्र संवर्णाय सन्नो भवत्वयमा सन्न इंद्र बृहस्पति सन्नो विष्णु रुक्माय स्वाहा। इदं दिव्यंगतायात्मनं शांति अर्थे कल्याणार्थे इदं नमः। ગાયત્રી મંત્રાહુતિ। હવે તમને બધાને ગાયત્રી મંત્ર તો આવડતો જ છે એટલે તમે બધા બોલજો। ઓમ ભૂર્ભુવઃ સ્વાહા તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાत् સ્વાહા। इदं गायत्री इदं नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ओम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् उर्वारुकमिव बन्धनं मृत्युमोक्ष्यमामृतं स्वाहा। इदं महामृत्युंजय इदं नमः। હવે પછી 3 આહુતિ તમે આ ઘરની અંદર જે ઘર લીધું છે એ ઘરની અંદર તમે સુખ શાંતિ આનંદ અને પ્રેમથી રહી શકો। જીવનમાં આવતી બધી મુશ્કેલીઓ દૂર થાય અને તમે શાંતિ અને સુખ મળે એ માટે આપણે 3 વાર તમારા ત્રણેયને માટે 3 વાર આહુતિ આપીએ છીએ। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ओम भूर्भुवः